हिरण्यवर्णाश्रियत्वावकाजान् जातकस्य भोजास्किन्दः जावरणो जातिमध्ये सत्यामृते अभवस्यञ्जनानाम् यासां देवादिपुण्यस्य वक्षत्या अन्तरिक्षे बहुधा भवन्ति शिवीरमाजक्षुजा पश्यता पश्यवजा दर्वोपस्पृशुदत्वजन्मे संप्रजतीरहावनदताहते वरुणेन कामग्रस्यन्दमाना अवीपरतमोहिकम् इन्द्रो वसन्तिभिर्देवीस्तस्मात्त्वान्नामबोधिकम् देवो देवो अत्यतिष्ठत्स्यन्दमाना जतावशम् तस्मात्मुच्यते आपो भद्राकृतिताप आसुरग्नि सोमो विभ्रत्यापजित्था मधुभुजावरम् नात्रवम् यदावः आपोहिष्टामजो भुवस्तान ऊर्जे दधातन हेरणायुजक्षते योगस्यपतमोरसस्तस्य भाजयते हनः अस्मारङ्गमामभोजस्य क्षजा जजिन्वथा विसृजस्वान्तरिक्षे जतस्वपृथिव्या सम्भव ब्रह्मवर्चसमसि ब्रह्मवर्चसा जत्वा पवित्रेण विचर्षणिः पुनन्तु मा देवजनाः पुनन्तु मनबोधिया पुनन्तु येन देवाः पवित्रेण येन सहस्रधारेण राजापत्यं पवित्रं प्रमुणाभिः पुनातु मा स्वस्तिरस्तुनः रुणाय नमः विश्वक्सेनाय नमः मध्यमाचमणीयं समर्पयामि सर्वोपचारान् समर्पयामि ఏడుకొండలవాడ వెంకటరమణ గోవింద